ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातिरतरच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुगमुखामृत द्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयतयोतरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितितीर्षदां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वनुनेन्द्ररुद्रमरुदस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म वासदां पुरतो मम। भूतैर्महद्भिर्ययिमा पुरो विभुः निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अध सप्तविंशतितमोऽध्यायः। श्रीभगवानुवाच प्रकृतिस्थोऽपि पुरुषो नाज्यते प्राकृतैर्गुणैः अविकारादकृत्वात् निर्गुणत्वाजलार्कवत् स एष यर्हि प्रकृतेः गुणैष्वभिविज्यते अहं क्रियाभिमूढात्मा कर्ता स्मृत्यभिमन्यते तेन संसारपदवीम् अवशोभ्येत्य निर्वृतः प्रासङ्गिकै कर्मदोषै सदं सन्मिश्रयोनिषु अर्थे ह्यद्विद्यमानो मानेऽपि संसृतिर्न निवर्तते ध्यायदो विषयानस्य स्वप्नेनर्थो गतो यदा अद एव शनैश्चित्तं प्रसक्तं असदां पथि भक्तियोगेन तीव्रेण विरक्त्या च नयेद्वशं यमादिभिर्योगपदैः अभ्यसञ्जश्रद्धयान्वितः मयि भावेन सत्येन मत्कथाश्रवणेन च सर्वभूतसमत्वेन निर्वैरेण प्रसङ्गतः ब्रह्मचर्येण मौनेन स्वधर्मेण बलीयसा यदृच्छयोपलब्धेन सन्तुष्टो मिदभुङ्मुनिः विविक्तः शरणः शान्तो मैत्रः करुण आत्मवान् सानुबन्धे च देहेऽस्मिन् कुर्वन्न सदाग्रहम् ज्ञानेन दृष्टतत्त्वेन प्रकृते पुरुषस्य च निवृत्तबुद्ध्यवस्थानो भूरि धूरिभूतान्यदर्शनः उपलभ्यात्मनात्मानं चक्षुषेवार्कदामृतक् मुक्तलिङ्गं सदा भासम् असदि प्रतिपद्यते सदो बन्धुम् असच्चक्षुर्सर्वानुस्यूतम् अद्वयम् यदा जलस्थ आभासः स्थलस्तेनावदृश्यते स्वाभावसेन तदा सूर्य
जलस्तेन दिवि स्थितः एवं त्रिवर्दहङ्गारो भूतेन्द्रियं मनोमयैः स्वाभासैर्लक्षितोनेन सदाभासेन सत्यदृक् भूतसूक्ष्मेन्द्रियं मनो बुद्ध्यादिष्विह निद्रया लीनेष्वः सदि यस्तत्र विनिद्रो निरहं क्रियः मन्यमानस्तदात्मानम् अष्टो नष्टवमृन्मृषा नष्टेऽहं करणे द्रष्टा नष्टवित्त इवातुरः एवं प्रत्यवमर्श्यासाम् आत्मानं प्रतिपद्यते साहङ्गारस्य द्रव्यस्य योऽवस्थानम् अनुग्रहः देवहूतिरुवाच पुरुषं प्रकृतिर्ब्रह्मन् न विमुञ्जति कर्हिचित् अन्योन्यापाश्रयत्वा च नित्यत्वादनयो प्रभो यदा गन्धस्य भूमेश्च न भावो व्यतिरेकतः अवां रहस्य च यदाह तदा बुद्धे परस्य च अगर्तु कर्मबन्धोऽयं पुरुषस्य यदाश्रयः गुणेषु तत्सु प्रकृतेः कैवल्यं तेष्वदः कदम् क्वचित्तत्त्वावमर्शेन निवृत्तं वयमुद्भणम् अनिमित्तं निमित्तत्वात् पुनः प्रत्यवतिष्ठते श्रीभगवानुवाच अनिमित्तनिमित्तेन स्वधर्मेणामलात्मना तीव्रया मयि भक्ता च श्रुतः संवृतयाचरम् ज्ञानेन दृष्टतत्त्वेन वैराग्येण बलीयसा तपोयुक्तेन योगेन त्रिप्राणं तत्समाधिना प्रकृतिपुरुषस्येह दह्यमाना त्वदर्निशम् तिरोभवित्रिशैनज्ञ अग्नेर्योनिविरिवारणि भुक्तभोगा परित्यक्ता दृष्टदोषा च नित्यशः नेश्वरस्याशुभं दत्ते स्वे महिन्मयि सिस्तरः यदा ह्यप्रतिबुद्धस्य प्रस्थाप्याचो बहिनिर्भवत् स एव प्रतिबुद्धस्य न वै मोहाय कल्पते एवं विदिततत्त्वस्य प्रकृतिर्मयि मानसं युञ्जतो नापकुरुदा आत्मारामस्य कर्हि चेत् यदैवम् अध्यरात्मरतः कालेन बहुजन्मना सर्वत्र जातवैराग्य आब्रह्मभुवनान् मुनिः मद्भक्तप्रतिबुद्धार्थो मत्प्रसादेन भूयसा निःश्रेयसं स्वसंस्थानं कैवल्याख्यं मदाश्रयं प्राप्नोति ह्याञ्जसा धीरः स्वदृशा छिन्न संशयः यत्तत्त्वात् न निवर्तेत योगी लिङ्गाद्विनिर्गते यदा न योगोपस्थितासु चेतो मया सुसिद्धस्य विषज्जते अनन्यकेतुष्वदमे गति स्यात् अत्यन्तिकी यत्र न मृत्युहासः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने सप्तविंशतितमोऽध्यायः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द